ఆ దేవదేవతలను పులకరింపచేసే అద్భుతమైన పాటలను సుమన్ టీవీ వారి డివోషనల్ టైంలో మీరు కూడా ప్రతిరోజు వినాలనుకుంటే వెంటనే మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మంచి ఉదయంతో రోజంతా సంతోషంగా ప్రశాంతంగా ఉండండి. విశ్వేశం మాధవం దుండిం దండపాణిం చ భైరవం వందే కాశీం గుహాం గంగాం భవానీం మణికర్ణికం. उत्तिष्ठ काशी भगवान् प्रभु विश्वनाथो गङ्गोर्मिसङ्गतिशुभैः परिभूषितोब्जैः श्रीदुण्डिभैरवमुखैः सहितान्नपूर्णा माता च वाञ्छति मुदा तव सुप्रभातम्. ब्रह्मा मुरारिस्त्रिपुरान्तकारिः भानुः शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे भुवि सुप्रभातम्. वाराणसी स्थित गजानन दुण्डिराजा तापत्रयापहरणे प्रदिता प्रभावा आनन्दकन्दलकुलप्रसवैकभूमे नित्यं समस्तजगतः कुरु सुप्रभातम्. ब्रह्मद्रवोपमितगाङ्गपयः पवाहैः पुण्यैः सदैव परिचुम्बितपादपद्मे मध्यैकिलामरगणैः परिसेव्यमाने श्रीकाशिके कुरु सदा भुवि सुप्रभातम्. प्रत्नैरसङ्ख्यमठमन्दिरतीर्थकुण्डा प्रासादघट्टनिवहैः विदुषां वरैश्च आवर्जयस्य किल विश्वमनांसि नित्यं श्रीकाशिके कुरु सदा भुवि सुप्रभातम्. वाञ्छन्ति नास्तसमये शरणं भवत्याः हे कोटिकोटिजनमुक्तिविधानदक्षे श्रीकाशिके कुरु सदा भुवि सुप्रभातम्. तीर्थानां प्रवरा मनोरथकरी संसारपारापरा सन्दानन्दिगणेश्वरैरुपहिता दैवैरशैः स्तुता या शम्भोर्मणिकुण्डलैककणिका विष्णोत्तपोदीर्घिका सेयं श्रीमणिकर्णिका भगवती देयात् सदा मङ्गलम्. अभिनवबिसवल्ली पादपद्मस्य विष्णोः मदनमथनमैल्मेर्यामालती पुष्पमाला जयति जयपताककाप्यसौ मोक्षलक्ष्म्याः गङ्गां वारि मनोहरी मुरारिचरणच्युताम्. त्रिपुरारि शिराश्चारी पापहारी पुनातु माम्. विघ्नावासनिवासकारणमहागण्डस्थलालम्बितः सिन्धूरारुणपुज्जचन्द्रकिरणप्रच्चादिनागच्छवि श्रीविघ्नेश्वरवल्लभो गिरिजाय सानन्दमानन्दितः स्मेरास्यस्तव दुण्डिराजमुदितो देयात् सदा मङ्गलम्. कण्ठे यस्य लसत्करालगरलं गङ्गाजलं मस्तके वामाङ्गे गिरिराजराजतनया जाया भवानी सती नन्दिस्कन्दगणाधिराजसहिता श्रीविश्वनाथप्रभुः काशीमन्दिरसंस्थितोऽखिलगुरु देयात् सदा मङ्गलम्. श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं स्वर्वगतः कुरु सुप्रभातम्. श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं सर्वजगतः कुरु सुप्रभातम्.
श्रीविश्वनाथ वृषभध्वज विश्ववन्द्य सृष्टिस्थितिप्रलयकारक देवदेव वाचामगोचर महर्षिसुताद्रिपद्मा वाराणसीपुरपते कुरु सुप्रभातम्। श्रीविश्वनाथ भवभञ्जन दिव्यभावा गङ्गाधरा प्रमथवन्दितसुन्दराङ्गा नागेन्द्रहारनत भक्तभयापहारा वाराणसीपुरपते कुरु सुप्रभातम्। श्रीविश्वनाथ तव पादयुगं नमामि नित्यं तवैव शिवनाम हृदा स्मरामि वाचं तवैव यशसा नगभूषयामि वाराणसीपुरपते कुरु सुप्रभातम्। काशीनिवासमुनिसेवितपादपद्मा गङ्गाजलौघपरिषिक्तजटाकलापा अस्याखिलस्य जगतः न चराचरस्य वाराणसीपुरपते कुरु सुप्रभातम्। गङ्गाधराद्रितनया प्रियशान्तमूर्ते वेदान्तवेद्य सकलेश्वर विश्वमूर्ते कूटस्थनित्यनिखिलागमगीतकीर्ते वाराणसीपुरपते कुरु सुप्रभातम्। विश्वं समस्तमिदमद्य गणानखारे मोहात्मके निपतितं जडतामुपेतं भासा विभास्वपरया तदमोघशक्ते वाराणसीपुरपते कुरु सुप्रभातम्। सूनुः समस्तजनविघ्नविनाशदक्षो भार्यान्नदाननिरताविरतं जनेभ्यः ह्यातः स्वयं च शिवकृत्सकलार्थिभाजां वाराणसीपुरपते कुरु सुप्रभातम्। ये नो समन्ति न जपन्ति न च मनन्ति नो वालवन्ति विलपन्ति निवेदयन्ति तेषामबोधशिशुतुल्यधियां नराणां श्रीकण्ठकण्ठद्रुतपन्नगनीलकण्ठा सोत्कण्ठभक्तनिवहोपतिपोपकण्ठा भस्माङ्गरागपरिशोभितसर्वदेहा वाराणसीपुरपते कुरु सुप्रभातम्। श्रीपार्वतीहृदयवल्लभपञ्चवक्त्रा श्रीनीलकण्ठनृकपालकलापमाला श्रीविश्वनाथमृदुपङ्कजमञ्जुपादा वाराणसीपुरपते कुरु सुप्रभातम्। दुग्धप्रवाहकमनीयतरङ्गभङ्गे पुण्यप्रवाहपरिपावितभक्तसङ्गे नित्यं तपस्विजनसेवितपादपद्मे गङ्गे शरण्यशिवदे कुरु सुप्रभातम्। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनादं श्रीविश्वनाथं शरणं प्रपद्ये। विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानीं मणिकार्णिकम्। उत्तिष्ठ काशी भगवान् प्रभु विश्वनाथो गङ्गोर्मिसङ्गतिशुभैः परिभूषितोब्जैः श्रीदुण्डिभैरवमुखैः सहितान्नपूर्णा माता च वाञ्छति मुदा तव सुप्रभातम्। ब्रह्मा मुरारिस्त्रिपुरान्तकारिः भानुः शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे भुवि सुप्रभातम्। वाराणसीस्थितगजाननदुण्डिराजा तापत्रयापहरणे प्रदिता प्रभावा
आनन्दकन्दलकुलप्रसवैकभूमे नित्यं समस्तजगतः कुरु सुप्रभातं। ब्रह्मद्रवोपमितगाङ्गपयः पवाहैः पुण्यैः सदैव परिचुम्बितपादपद्मे मध्यैकिलामरगणैः परिसेव्यमाने श्रीकाशिके कुरु सदा भुवि सुप्रभातम्। प्रत्नैरसङ्ख्यमठमन्दिरतीर्थकुण्डा प्रासादघट्टनिवहैः विदुषां वरैश्च आवर्जयस्य किल विश्वमनांसि नित्यम् श्रीकाशिके कुरु सदा भुवि सुप्रभातम्। वाञ्छन्ति नास्तसमये शरणं भवत्याः हे कोटिकोटिजनमुक्तिविधानदक्षे श्रीकाशिके कुरु सदा भुवि सुप्रभातम्। तीर्थानां प्रवरा मनोरथकरी संसारपारापरा सन्दानन्दिगणेश्वरैरुपहिता दैवैरशैः स्तुता या शम्भोर्मणिकुण्डलैककणिका विष्णोत्तपोदीर्घिका सेयं श्रीमणिकर्णिका भगवती देयात् सदा मङ्गलम्। अभिनवबिसवल्ली पादपद्मस्य विष्णोः मदनमथनमैल्मेर्यामालती पुष्पमाला जयति जयपताककाप्यसौ मोक्षलक्ष्म्याः गङ्गां वारि मनोहरी मुरारिचरणच्युतां त्रिपुरारि शिराश्चारी पापहारी पुनातु माम् विघ्नावासनिवासकारणमहागण्डस्थलालम्बितः सिन्धूरारुणपुज्जचन्द्रकिरणप्रच्चादिनागच्छवि श्रीविघ्नेश्वरवल्लभो गिरिजायसानन्दमानन्दितः स्मेरास्यस्तव दुण्डिराजमुदितो देयात् सदा मङ्गलम्। कण्ठे यस्य लसत्करालगरलं गङ्गाजलं मस्तके वामाङ्गे गिरिराजराजतनया जाया भवानी सती नन्दिस्कन्दगणाधिराजसहिता श्रीविश्वनाथप्रभुः काशीमन्दिरसंस्थितोऽखिलगुरुदेयात् सदा मङ्गलम्। श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं स्वर्वगतः कुरु सुप्रभातम्। श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं सर्वजगतः कुरु सुप्रभातम्। श्रीविश्वनाथवृषभध्वज विश्ववन्द्या सृष्टिस्थितिप्रलयकारक देवदेव वाचामगोचरमहर्षिसुताद्रिपद्मा वाराणसीपुरपते कुरु सुप्रभातम्। श्रीविश्वनाथ भवभञ्जन दिव्यभावा गङ्गाधरा प्रमथवन्दितसुन्दराङ्गा नागेन्द्रहारनत भक्तभयापहारा वाराणसीपुरपते कुरु सुप्रभातम्। श्रीविश्वनाथ तव पादयुगं नमामि नित्यं तवैव शिवनामहृदा स्मरामि वाचं तवैव यशसा नगभूषयामि वाराणसीपुरपते कुरु सुप्रभातम्। काशीनिवासमुनिसेवितपादपद्मा गङ्गाजलौघपरिषिक्तजटाकलापा अस्याखिलस्य जगतः न चराचरस्य वाराणसीपुरपते कुरु सुप्रभातम्। गङ्गाधराद्रितनया प्रियशान्तमूर्ते
वेदान्तवेद्य सकलेश्वर विश्वमूर्ते कूटस्थनित्यनिखिलागमगीतकीर्ते वारणासीपुरपते कुरु सुप्रभातम् विश्वं समस्तमिदमत्यगनानखारे मोहात्मके निपतितं जडतामुपेतं भासा विभास्वपरया तदमोघशक्ते वारणासीपुरपते कुरु सुप्रभातम् सूनुः समस्तजनविघ्नविनाशदक्षो भार्यान्नदाननिरताविरतं जनेभ्यः ह्यातः स्वयं च शिवकृत्सकलार्थिभाजां वारणासीपुरपते कुरु सुप्रभातम् ये नो समन्ति न जपन्ति न च मनन्ति नो वालवन्ति विलपन्ति निवेदयन्ति तेषामबोधशिशुतुल्यधियां नराणां श्रीकण्ठकण्ठद्रुतपन्नगनीलकण्ठा सोत्कण्ठभक्तनिवहोपतिपोपकण्ठा भस्माङ्गरागपरिशोभितसर्वदेहा वारणासीपुरपते कुरु सुप्रभातम् श्रीपार्वतीहृदयवल्लभपङ्चवक्त्रा श्रीनीलकण्ठनृकपालकलापमाला श्रीविश्वनाथमृदुपङ्कजमञ्जुपादा वारणासीपुरपते कुरु सुप्रभातम् दुग्धप्रवाहकमनीयतरङ्गभङ्गे पुण्यप्रवाहपरिपावितभक्तसङ्गे नित्यं तपस्विजनसेवितपादपद्मे गङ्गे शरण्यशिवदे कुरु सुप्रभातम् सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दं वारणासीनाथमनाथनादं श्रीविश्वनाथं शरणं प्रपद्ये विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानीं मणिकार्णिकम् उत्तिष्ठ काशी भगवान् प्रभुविश्वनाथो गङ्गोर्मिसङ्गतिशुभैः परिभूषितोब्जैः श्रीदुण्डिभैरवमुखैः सहितान्नपूर्णा माता च वाञ्छति मुदा तव सुप्रभातम् ब्रह्मा मुरारिस्त्रिपुरान्तकारिः भानुः शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे भुवि सुप्रभातम् वारणासी स्थितगजाननदुण्डिराजा तापत्रयापहरणे प्रदिता प्रभावा आनन्दकन्दलकुलप्रसवैकभूमे नित्यं समस्तजगतः कुरु सुप्रभातम् ब्रह्मद्रवोपमितगाङ्गपयः पवाहैः पुण्यैः सदैव परिचुम्बितपादपद्मे मध्यैकिलामरगणैः परिसेव्यमाने श्रीकाशिके कुरु सदा भुवि सुप्रभातम् प्रत्नैरसङ्ख्यमठमन्दिरतीर्थकुण्डा प्रासादघट्टनिवहैः विदुषां वरैश्च आवर्जयस्य किल विश्वमनांसि नित्यं श्रीकाशिके कुरु सदा भुवि सुप्रभातम् वाञ्छन्ति नास्तसमये शरणं भवत्याः हे कोटिकोटिजनमुक्तिविधानदक्षे श्रीकाशिके कुरु सदा भुवि सुप्रभातम् तीर्थानां प्रवरा मनोरथकरी संसारपारापरा सन्दानन्दिगणेश्वरैरुपहिता दैवैरशैः स्तुता
या शम्भोर्मणिकुण्डलैककणिका विष्णोत्तपो दीर्घिका सेयं श्रीमणिकर्णिका भगवती देयात् सदा मङ्गलम्। अभिनवबिसवल्ली पादपद्मस्य विष्णोः मदनमथनमैल्मेर्या मालती पुष्पमाला जयति जयपताककाप्यसौ मोक्षलक्ष्म्याः गङ्गां वारि मनोहरी मुरारिचरणच्युतां त्रिपुरारि शिराश्चारी पापहारी पुनातु माम् विघ्नावासनिवासकारणमहागण्डस्थलालम्बितः सिन्धूरारुणपुज्जचन्द्रकिरणप्रच्चादिनागच्छवि श्रीविघ्नेश्वरवल्लभो गिरिजायसानन्दमानन्दितः स्मेरास्यस्तव दुण्डिराजमुदितो देयात् सदा मङ्गलम्। कण्ठे यस्य लसत्करालगरलं गङ्गाजलं मस्तके वामाङ्गे गिरिराजराजतनया जाया भवानी सती नन्दिस्कन्दगणाधिराजसहिता श्रीविश्वनाथप्रभुः काशीमन्दिरसंस्थितोऽखिलगुरुदेयात् सदा मङ्गलम्। श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं स्वर्वगतः कुरु सप्रभातम्। श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं सर्वजगतः कुरु सुप्रभातम्। श्रीविश्वनाथवृषभध्वज विश्ववन्द्या सृष्टिस्थितिप्रलयकारक देवदेव वाचामगोचरमहर्षिसुताद्रिपद्मा वाराणसीपुरपते कुरु सुप्रभातम्। श्रीविश्वनाथ भवभञ्जन दिव्यभावा गङ्गाधरा प्रमथवन्दितसुन्दराङ्गा नागेन्द्रहारनत भक्तभयापहारा वाराणसीपुरपते कुरु सुप्रभातम्। श्रीविश्वनाथ तव पादयुगं नमामि नित्यं तवैव शिवनामहृदा स्मरामि वाचं तवैव यशसा नगभूषयामि वाराणसीपुरपते कुरु सुप्रभातम्। काशीनिवासमुनिसेवितपादपद्मा गङ्गाजलौघपरिषिक्तजटाकलापा अस्याखिलस्य जगतः न चराचरस्य वाराणसीपुरपते कुरु सुप्रभातम्। गङ्गाधराद्रितनया प्रियशान्तमूर्ते वेदान्तवेद्यसकलेश्वर विश्वमूर्ते कूटस्थनित्यनिखिलागमगीतकीर्ते वाराणसीपुरपते कुरु सुप्रभातम्। विश्वं समस्तमिदमद्य गणानखारे मोहात्मके निपतितं जडतामुपेतं भासा विभास्वपरया तदमोघशक्ते वाराणसीपुरपते कुरु सुप्रभातम्। सूनुः समस्तजनविघ्नविनाशदक्षो भार्यान्नदाननिरताविरतं जनेभ्यः ह्यातः स्वयं च शिवकृत्सकलार्थिभाजां वाराणसीपुरपते कुरु सुप्रभातम्। ये नो समन्ति न जपन्ति न चामनन्ति नो वालवन्ति विलपन्ति निवेदयन्ति तेषामबोधशिशुतुल्यधियां नराणां श्रीकण्ठकण्ठद्रुतपन्नगनीलकण्ठा सोत्कण्ठभक्तनिवहोपतिपोपकण्ठा
भस्माङ्गरागपरिशोभितसर्वदेहा वारणासीपुरपते कुरु सुप्रभातम्। श्रीपार्वतीहृदयवल्लभपञ्चवक्त्रा श्रीनीलकण्ठनृकपालकलापमाला श्रीविश्वनाथमृदुपङ्कजमञ्जुपादा वारणासीपुरपते कुरु सुप्रभातम्। दुग्धप्रवाहकमनीयतरङ्गभङ्गे पुण्यप्रवाहपरिपावितभक्तसङ्गे नित्यं तपस्विजनसेवितपादपद्मे गङ्गे शरण्यशिवदे कुरु सुप्रभातम्। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दं वारणासीनाथमनाथनादं श्रीविश्वनाथं शरणं प्रपद्ये। विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानीं मणिकार्णिकम्। उत्तिष्ठ काशी भगवान् प्रभुविश्वनाथो गङ्गोर्मिसङ्गतिशुभैः परिभूषितोब्जैः श्रीदुण्डिभैरवमुखैः सहितान्नपूर्णा माता च वाञ्छति मुदा तव सुप्रभातम्। ब्रह्मा मुरारिस्त्रिपुरान्तकारिः भानुः शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे भुवि सुप्रभातम्। वारणासी स्थितगजाननदुण्डिराजा तापत्रयापहरणे प्रदिता प्रभावा आनन्दकन्दलकुलप्रसवैकभूमे नित्यं समस्तजगतः कुरु सुप्रभातम्। ब्रह्मद्रवोपमितगाङ्गपयः पवाहैः पुण्यैः सदैव परिचुम्बितपादपद्मे मध्यैकिलामरगणैः परिसेव्यमाने श्रीकाशिके कुरु सदा भुवि सुप्रभातम्। प्रत्नैरसङ्ख्यमठमन्दिरतीर्थकुण्डा प्रासादघट्टनिवहैः विदुषां वरैश्च आवर्जयस्य किल विश्वमनांसि नित्यम्। श्रीकाशिके कुरु सदा भुवि सुप्रभातम्। वाञ्छन्ति नास्तसमये शरणं भवत्याः हे कोटिकोटिजनमुक्तिविधानदक्षे श्रीकाशिके कुरु सदा भुवि सुप्रभातम्। तीर्थानां प्रवरा मनोरथकरी संसारपारापरा सन्दानन्दिगणेश्वरैरुपहिता दैवैरशैः स्तुता या शम्भोर्मणिकुण्डलैककणिका विष्णोत्तपोदीर्घिका सेयं श्रीमणिकर्णिका भगवती देयात् सदा मङ्गलम्। अभिनवबिसवल्ली पादपद्मस्य विष्णोः मदनमथनमैल्मेर्यामालती पुष्पमाला जयति जयपताककाप्यसौ मोक्षलक्ष्म्याः गङ्गां वारि मनोहरी मुरारिचरणच्युतां त्रिपुरारि शिराश्चारी पापहारी पुनातु माम्। विघ्नावासनिवासकारणमहागण्डस्थलालम्बितः सिन्धूरारुणपुज्जचन्द्रकिरणप्रच्चादिनागच्छवि श्रीविघ्नेश्वरवल्लभो गिरिजाय सानन्दमानन्दितः स्मेरास्यस्तव दुण्डिराजमुदितो देयात् सदा मङ्गलम्। कण्ठे यस्य लसत्करालगरलं गङ्गाजलं मस्तके वामाङ्गे गिरिराजराजतनया जाया भवानी सती
नन्दिस्कन्दगणाधिराजसहिता श्रीविश्वनाथप्रभुः काशीमन्दिरसंस्थितोऽखिलगुरुदेयात् सदा मङ्गलम्। श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं सर्वगतः कुरु सुप्रभातम्। श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं सर्वजगतः कुरु सुप्रभातम्। श्रीविश्वनाथवृषभध्वज विश्ववन्द्या सृष्टिस्थितिप्रलयकारक देवदेव वाचामगोचरमहर्षिसुताद्रिपद्मा वाराणसीपुरपते कुरु सुप्रभातम्। श्रीविश्वनाथ भवभञ्जन दिव्यभावा गङ्गाधरा प्रमथवन्दितसुन्दराङ्गा नागेन्द्रहारनतभक्तभयापहारा वाराणसीपुरपते कुरु सुप्रभातम्। श्रीविश्वनाथ तव पादयुगं नमामि नित्यं तवैव शिवनाम हृदा स्मरामि वाचं तवैव यशसा नगभूषयामि वाराणसीपुरपते कुरु सुप्रभातम्। काशीनिवासमुनिसेवितपादपद्मा गङ्गाजलौघपरिषिक्तजटाकलापा अस्याखिलस्य जगतः न चराचरस्य वाराणसीपुरपते कुरु सुप्रभातम्। गङ्गाधराद्रितनया प्रियशान्तमूर्ते वेदान्तवेद्यसकलेश्वर विश्वमूर्ते कूटस्थनित्यनिखिलागमगीतकीर्ते वाराणसीपुरपते कुरु सुप्रभातम्। विश्वं समस्तमिदमद्य गणानखारे मोहात्मके निपतितं जडतामुपेतं भासा विभास्वपरया तदमोघशक्ते वाराणसीपुरपते कुरु सुप्रभातम्। सूनुः समस्तजनविघ्नविनाशदक्षो भार्यान्नदाननिरताविरतं जनेभ्यः ह्यातः स्वयं च शिवकृत्सकलार्थिभाजां वाराणसीपुरपते कुरु सुप्रभातम्। ये नो समन्ति न जपन्ति न चामनन्ति नो वालवन्ति विलपन्ति निवेदयन्ति तेषामबोधशिशुतुल्यधियां नराणां श्रीकण्ठकण्ठद्रुतपन्नगनीलकण्ठा सोत्कण्ठभक्तनिवहोपतिपोपकण्ठा भस्माङ्गरागपरिशोभितसर्वदेहा वाराणसीपुरपते कुरु सुप्रभातम्। श्रीपार्वतीहृदयवल्लभपञ्चवक्त्रा श्रीनीलकण्ठनृकपालकलापमाला श्रीविश्वनाथमृदुपङ्कजमञ्जुपादा वाराणसीपुरपते कुरु सुप्रभातम्। दुग्धप्रवाहकमनीयतरङ्गभङ्गे पुण्यप्रवाहपरिपावितभक्तसङ्गे नित्यं तपस्विजनसेवितपादपद्मे गङ्गे शरण्यशिवदे कुरु सुप्रभातम्। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनादं श्रीविश्वनाथं शरणं प्रपद्ये। विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानीं मणिकार्णिकम्।
उत्तिष्ठ काशी भगवान् प्रभु विश्वनाथो गङ्गोर्मिसङ्गतिशुभैः परिभूषितोब्जैः श्रीदुण्डिभैरवमुखैः सहितान्नपूर्णा माता च वाञ्छति मुदा तव सुप्रभातम् ब्रह्मा मुरारिस्त्रिपुरान्तकारिः भानुः शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे भुवि सुप्रभातम् वाराणसी स्थित गजाननदुण्डिराजा तापत्रयापहरणे प्रदिता प्रभावा आनन्दकन्दलकुलप्रसवैकभूमे नित्यं समस्तजगतः कुरु सुप्रभातम् ब्रह्मद्रवोपमितगाङ्गपयः पवाहैः पुण्यैः सदैव परिचुम्बितपादपद्मे मध्यैकिलामरगणैः परिसेव्यमाने श्रीकाशिके कुरु सदा भुवि सुप्रभातम् प्रत्नैरसङ्ख्यमठमन्दिरतीर्थकुण्डा प्रासादघट्टनिवहैः विदुषां वरैश्च आवर्जयस्य किल विश्वमनांसि नित्यम् श्रीकाशिके कुरु सदा भुवि सुप्रभातम् वाञ्छन्ति नास्तसमये शरणं भवत्याः हे कोटिकोटिजनमुक्तिविधानदक्षे श्रीकाशिके कुरु सदा भुवि सुप्रभातम् तीर्थानां प्रवरा मनोरथकरी संसारपारापरा सन्दानन्दिगणेश्वरैरुपहिता दैवैरशैः स्तुता या शम्भोर्मणिकुण्डलैककणिका विष्णोत्तपोदीर्घिका सेयं श्रीमणिकर्णिका भगवती देयात् सदा मङ्गलम् अभिनवबिसवल्ली पादपद्मस्य विष्णोः मदनमथनमैल्मेर्यामालती पुष्पमाला जयति जयपताककाप्यसौ मोक्षलक्ष्म्याः गङ्गां वारि मनोहरी मुरारिचरणच्युताम् त्रिपुरारि शिराश्चारी पापहारी पुनातु माम् विघ्नावासनिवासकारणमहागण्डस्थलालम्बितः सिन्धूरारुणपुज्जचन्द्रकिरणप्रच्चादिनागच्छवि श्रीविघ्नेश्वरवल्लभो गिरिजायसानन्दमानन्दितः स्मेरास्यस्तव दुण्डिराजमुदितो देयात् सदा मङ्गलम् कण्ठे यस्य लसत्करालगरलं गङ्गाजलं मस्तके वामाङ्गे गिरिराजराजतनया जाया भवानी सती नन्दिस्कन्दगणाधिराजसहिता श्रीविश्वनाथप्रभुः काशीमन्दिरसंस्थितोऽखिलगुरुदेयात् सदा मङ्गलम् श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं स्वर्वगतः कुरु सुप्रभातम् श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं सर्वजगतः कुरु सुप्रभातम् श्रीविश्वनाथवृषभध्वज विश्ववन्द्या सृष्टिस्थितिप्रलयकारकदेवदेव वाचामगोचरमहर्षिसुताद्रिपद्मा वाराणसीपुरपते कुरु सुप्रभातम् श्रीविश्वनाथ भवभञ्जन दिव्यभावा गङ्गाधरा प्रमथवन्दितसुन्दराङ्गा नागेन्द्रहारनत भक्तभयापहारा
वारणासीपुरपते कुरु सुप्रभातम् श्रीविश्वनाथ तव पादयुगं नमामि नित्यं तवैव शिवनाम हृदा स्मरामि वाचं तवैव यशसा नगभूषयामि वारणासीपुरपते कुरु सुप्रभातम् काशीनिवासमुनिसेवितपादपद्मा गङ्गाजलौघपरिषिक्तजटाकलापा अस्याखिलस्य जगतः न चराचरस्य वारणासीपुरपते कुरु सुप्रभातम् गङ्गाधराद्रितनया प्रियशान्तमूर्ते वेदान्तवेद्यसकलेश्वर विश्वमूर्ते कूटस्थनित्यनिखिलागमगीतकीर्ते वारणासीपुरपते कुरु सुप्रभातम् विश्वं समस्तमिदमत्यगनानखारे मोहात्मके निपतितं जडतामुपेतं भासा विभास्वपरया तदमोघशक्ते वारणासीपुरपते कुरु सुप्रभातम् सूनुः समस्तजनविघ्नविनाशदक्षो भार्यान्नदाननिरताविरतं जनेभ्यः ह्यातः स्वयं च शिवकृत्सकलार्थिभाजां वारणासीपुरपते कुरु सुप्रभातम् ये नो समन्ति न जपन्ति न चामनन्ति नो वालवन्ति विलपन्ति निवेदयन्ति तेषामबोधशिशुतुल्यधियां नराणां श्रीकण्ठकण्ठद्रुतपन्नगनीलकण्ठा सोत्कण्ठभक्तनिवहोपतिपोपकण्ठा भस्माङ्गरागपरिशोभितसर्वदेहा वारणासीपुरपते कुरु सुप्रभातम् श्रीपार्वतीहृदयवल्लभपञ्चवक्त्रा श्रीनीलकण्ठनृकपालकलापमाला श्रीविश्वनाथमृदुपङ्कजमञ्जुपादा वारणासीपुरपते कुरु सुप्रभातम् दुग्धप्रवाहकमनीयतरङ्गभङ्गे पुण्यप्रवाहपरिपावितभक्तसङ्गे नित्यं तपस्विजनसेवितपादपद्मे गङ्गे शरण्यशिवदे कुरु सुप्रभातम् सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दं वारणासीनाथमनाथनादं श्रीविश्वनाथं शरणं प्रपद्ये विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानीं मणिकार्णिकम् उत्तिष्ठ काशी भगवान् प्रभुविश्वनाथो गङ्गोर्मिसङ्गतिशुभैः परिभूषितोब्जैः श्रीदुण्डिभैरवमुखैः सहितान्नपूर्णा माता च वाञ्छति मुदा तव सुप्रभातम् ब्रह्मा मुरारिस्त्रिपुरान्तकारिः भानुः शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे भुवि सुप्रभातम् वारणासी स्थितगजाननदुण्डिराजा तापत्रयापहरणे प्रदिता प्रभावा आनन्दकन्दलकुलप्रसवैकभूमे नित्यं समस्तजगतः कुरु सुप्रभातम् ब्रह्मद्रवोपमितगाङ्गपयः पवाहैः पुण्यैः सदैव परिचुम्बितपादपद्मे मध्यैकिलामरगणैः परिसेव्यमाने श्रीकाशिके कुरु सदा भुवि सुप्रभातम्
प्रत्नैरसङ्ख्यमठमन्दिरतीर्थकुण्डा प्रासादघट्टनिवहैः विदुषां वरैश्च आवर्ज्य यस्य किल विश्वमनांसि नित्यम् श्रीकाशिके कुरु सदा भुवि सुप्रभातम् वाञ्छन्ति नास्तसमये शरणं भवत्याः हे कोटिकोटिजनमुक्तिविधानदक्षे श्रीकाशिके कुरु सदा भुवि सुप्रभातम् तीर्थानां प्रवरा मनोरथकरी संसारपारापरा सन्दानन्दिगणेश्वरैरुपहिता दैवैरशैः स्तुता या शम्भोर्मणिकुण्डलैककणिका विष्णोत्तपोदीर्घिका सेयं श्रीमणिकर्णिका भगवती देयात् सदा मङ्गलम् अभिनवबिसवल्ली पादपद्मस्य विष्णोः मदनमथनमैल्मेर्यामालती पुष्पमाला जयति जयपताककाप्यसौ मोक्षलक्ष्म्याः गङ्गां वारि मनोहरी मुरारिचरणच्युतां त्रिपुरारि शिराश्चारी पापहारी पुनातु माम् विघ्नावासनिवासकारणमहागण्डस्थलालम्बितः सिन्धूरारुणपुज्जचन्द्रकिरणप्रच्चादिनागच्छवि श्रीविघ्नेश्वरवल्लभो गिरिजायसानन्दमानन्दितः स्मेरास्यस्तव दुण्डिराजमुदितो देयात् सदा मङ्गलम् कण्ठे यस्य लसत्करालगरलं गङ्गाजलं मस्तके वामाङ्गे गिरिराजराजतनया जाया भवानी सती नन्दिस्कन्दगणाधिराजसहिता श्रीविश्वनाथप्रभुः काशीमन्दिरसंस्थितोऽखिलगुरुदेयात् सदा मङ्गलम् श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं स्वर्वगतः कुरु सप्रभातम् श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं सर्वजगतः कुरु सुप्रभातम् श्रीविश्वनाथवृषभध्वज विश्ववन्द्या सृष्टिस्थितिप्रलयकारकदेवदेव वाचामगोचरमहर्षिसुताद्रिपद्मा वाराणसीपुरपते कुरु सुप्रभातम् श्रीविश्वनाथ भवभञ्जन दिव्यभावा गङ्गाधरा प्रमथवन्दितसुन्दराङ्गा नागेन्द्रहारनतभक्तभयापहारा वाराणसीपुरपते कुरु सुप्रभातम् श्रीविश्वनाथ तव पादयुगं नमामि नित्यं तवैव शिवनामहृदा स्मरामि वाचं तवैव यशसा नगभूषयामि वाराणसीपुरपते कुरु सुप्रभातम् काशीनिवासमुनिसेवितपादपद्मा गङ्गाजलौघपरिषिक्तजटाकलापा अस्याखिलस्य जगतः न चराचरस्य वाराणसीपुरपते कुरु सुप्रभातम् गङ्गाधराद्रितनया प्रियशान्तमूर्ते वेदान्तवेद्यसकलेश्वर विश्वमूर्ते कूटस्थनित्यनिखिलागमगीतकीर्ते वाराणसीपुरपते कुरु सुप्रभातम् विश्वं समस्तमिदमद्यगणानखारे मोहात्मके निपतितं जडतामुपेतं भासा विभास्वपरया तदमोघशक्ते
वारणासीपुरपते कुरु सुप्रभातम् सूनुः समस्तजनविघ्नविनाशदक्षो भार्यान्नदाननिरता विरतं जनेभ्यः ह्यातः स्वयं च शिवकृत्सकलार्थिभाजां वारणासीपुरपते कुरु सुप्रभातम् ये नो समन्ति न जपन्ति न च मनन्ति नो वालवन्ति विलपन्ति निवेदयन्ति तेषामबोधशिशुतुल्यधियां नराणां श्रीकण्ठकण्ठद्रुतपन्नगनीलकण्ठा सोत्कण्ठभक्तनिवहोपतिपोपकण्ठा भस्माङ्गरागपरिशोभितसर्वदेहा वारणासीपुरपते कुरु सुप्रभातम् श्रीपार्वतीहृदयवल्लभपङ्चवक्त्रा श्रीनीलकण्ठनृकपालकलापमाला श्रीविश्वनाथमृदुपङ्कजमञ्जुपादा वारणासीपुरपते कुरु सुप्रभातम् दुग्धप्रवाहकमनीयतरङ्गभङ्गे पुण्यप्रवाहपरिपावितभक्तसङ्गे नित्यं तपस्विजनसेवितपादपद्मे गङ्गे शरण्यशिवदे कुरु सुप्रभातम् सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दं वारणासीनाथमनाथनादं श्रीविश्वनाथं शरणं प्रपद्ये विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानीं मणिकार्णिकम् उत्तिष्ठ काशी भगवान् प्रभुविश्वनाथो गङ्गोर्मिसङ्गतिशुभैः परिभूषितोब्जैः श्रीदुण्डिभैरवमुखैः सहितान्नपूर्णा माता च वाञ्छति मुदा तव सुप्रभातम् ब्रह्मा मुरारिस्त्रिपुरान्तकारिः भानुः शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे भुवि सुप्रभातम् वारणासी स्थितगजाननदुण्डिराजा तापत्रयापहरणे प्रदिता प्रभावा आनन्दकन्दलकुलप्रसवैकभूमे नित्यं समस्तजगतः कुरु सुप्रभातम् ब्रह्मद्रवोपमितगाङ्गपयः पवाहैः पुण्यैः सदैव परिचुम्बितपादपद्मे मध्यैकिलामरगणैः परिसेव्यमाने श्रीकाशिके कुरु सदा भुवि सुप्रभातम् प्रत्नैरसङ्ख्यमठमन्दिरतीर्थकुण्डा प्रासादघट्टनिवहैः विदुषां वरैश्च आवर्जयस्य किल विश्वमनांसि नित्यम् श्रीकाशिके कुरु सदा भुवि सुप्रभातम् वाञ्छन्ति नास्तसमये शरणं भवत्याः हे कोटिकोटिजनमुक्तिविधानदक्षे श्रीकाशिके कुरु सदा भुवि सुप्रभातम् तीर्थानां प्रवरा मनोरथकरी संसारपारापरा सन्दानन्दिगणेश्वरैरुपहिता दैवैरशैः स्तुता या शम्भोर्मणिकुण्डलैककणिका विष्णोत्तपोदीर्घिका सेयं श्रीमणिकर्णिका भगवती देयात् सदा मङ्गलम् अभिनवबिसवल्ली पादपद्मस्य विष्णोः मदनमथनमैल्मेर्यामालती पुष्पमाला जयति जयपताककाप्यसौ मोक्षलक्ष्म्याः गङ्गां वारि मनोहरी मुरारिचरणच्युतां
त्रिपुरारि शिराश्चारी पापहारी पुनातु मां विघ्नावासनिवासकारणमहागण्डस्थलालम्बितः सिन्धूरारुणपुज्जचन्द्रकिरणप्रच्चादिनागच्छवि श्रीविघ्नेश्वरवल्लभो गिरिजाय सानन्दमानन्दितः स्मेरास्यस्तव दुण्डिराजमुदितो देयात् सदा मङ्गलम् कण्ठे यस्य लसत्करालगरलं गङ्गाजलं मस्तके वामाङ्गे गिरिराजराजतनया जाया भवानी सती नन्दिस्कन्दगणाधिराजसहिता श्रीविश्वनाथप्रभुः काशीमन्दिरसंस्थितोऽखिलगुरुदेयात् सदा मङ्गलम् श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं स्वर्वगतः कुरु सप्रभातम् श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं सर्वजगतः कुरु सुप्रभातम् श्रीविश्वनाथवृषभध्वज विश्ववन्द्या सृष्टिस्थितिप्रलयकारकदेवदेव वाचामगोचरमहर्षिसुताद्रिपद्मा वाराणसीपुरपते कुरु सुप्रभातम् श्रीविश्वनाथ भवभञ्जन दिव्यभावा गङ्गाधरा प्रमथवन्दितसुन्दराङ्गा नागेन्द्रहारनतभक्तभयापहारा वाराणसीपुरपते कुरु सुप्रभातम् श्रीविश्वनाथ तव पादयुगं नमामि नित्यं तवैव शिवनामहृदा स्मरामि वाचं तवैव यशसा नगभूषयामि वाराणसीपुरपते कुरु सुप्रभातम् काशीनिवासमुनिसेवितपादपद्मा गङ्गाजलौघपरिषिक्तजटाकलापा अस्याखिलस्य जगतः न चराचरस्य वाराणसीपुरपते कुरु सुप्रभातम् गङ्गाधराद्रितनया प्रियशान्तमूर्ते वेदान्तवेद्यसकलेश्वर विश्वमूर्ते कूटस्थनित्यनिखिलागमगीतकीर्ते वाराणसीपुरपते कुरु सुप्रभातम् विश्वं समस्तमिदमद्यगणानखारे मोहात्मके निपतितं जडतामुपेतं भासा विभास्वपरया तदमोघशक्ते वाराणसीपुरपते कुरु सुप्रभातम् सूनुः समस्तजनविघ्नविनाशदक्षो भार्यान्नदाननिरताविरतं जनेभ्यः ह्यातः स्वयं च शिवकृत्सकलार्थिभाजां वाराणसीपुरपते कुरु सुप्रभातम् ये नो समन्ति न जपन्ति न चामनन्ति नो वालवन्ति विलपन्ति निवेदयन्ति तेषामबोधशिशुतुल्यधियां नराणां श्रीकण्ठकण्ठद्रुतपन्नगनीलकण्ठा सोत्कण्ठभक्तनिवहोपतिपोपकण्ठा भस्माङ्गरागपरिशोभितसर्वदेहा वाराणसीपुरपते कुरु सुप्रभातम् श्रीपार्वतीहृदयवल्लभपञ्चवक्त्रा श्रीनीलकण्ठनृकपालकलापमाला श्रीविश्वनाथमृदुपङ्कजमञ्जुपादा वाराणसीपुरपते कुरु सुप्रभातम् दुग्धप्रवाहकमनीयतरङ्गभङ्गे
पुण्यप्रवाहपरिपावितभक्तसङ्गे नित्यं तपस्वि जनसेवितपादपद्मे गङ्गे शरण्यशिवदे कुरु सुप्रभातम् सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दं वारणासीनाथमनाथनादं श्रीविश्वनाथं शरणं प्रपद्ये।